ओम श्री परमात्मने नमः। अथ श्री वाल्मीकि रामायणं श्री विघ्नेश्वर ध्यानं शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वागीशात्याय सुमनसः सर्वार्थानामुपक्रमे यत् यं नत्वा हृदकृत्याः स्युस्तं नमामि गजाननं। श्री सरस्वती प्रार्थना दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयी मक्षमालाधरं ददाना हस्तेनैकेन वत्मं सितमपि च सुखं पुस्तकं चापरेण पासा कुन्देन्दु शङ्खस्फटिकमणिनिव पासमाना समाना सा मे वाक्ते वदेयं दिवस निवसतु वदने सर्वदा सुप्रसन्ना। श्री वाल्मीकि तुदिः। भूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकि कोकिलं। वाल्मीकिर्मुनिसिंहस्य कवितावनशालिनः शृण्वन् रामकथानादं को न याति परां गतिं यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेदसमः कल्मषम्। श्री हनुमत् स्तुतिः। अंजनानंदनं वीरं जानकी शोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। यत् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरदूतमुख्यं श्रीरामदूतं शिरसा नमामि। श्रीरामध्यानम्। वेदवेद्ये पुरे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षात् रामायणात्मना। वैदेही सहितं सुरद्रुमतले हैमे महामण्टपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम्। अग्रे वाचयति प्रपञ्चनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलम्। श्री संक्षेप रामायणम्। ओम श्री परमात्मने नमः। तपस्वाध्याय निरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवं कोऽन्यस्मिन् सम्रादल्लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च गोयुक्तः सर्वभूतेषु कोहितः विद्वान् कः कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् कोचितक्रोधो द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरं श्रुत्वा चैतत्त्रिलोकज्ञो वाल्मीकिर्नारदो वचः श्रूयतामिति चामन्त्र्य प्रहृष्टो वाक्यमब्रवीत्। भगवाश्चैव एतया गुणाः मुने वक्ष्याम्यहं बुद्धा
तैर्युक्तः श्रूयतां नरक विश्वाभुवं च प्रभवः रामो नाम जनैश्रुतः नियतात्मा महावीर्यो सुविमान् रथि बुद्धिमान् नीतिमान् वाग्मी श्रीमान् चतुर्निबर्हणक विपुलांशो महाबाहुः पम्बुग्रीवो महाहनुः महारष्को महेश्वासो ऊढजत्रूररिन्दमक आजानुबाहुः सुललाडस्विक्रमः सहस्रम विभक्ताङ्कः स्निग्धवर्णप्रभावान् दीनवक्षा विशालाक्षो लक्ष्मीमातुबलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां रक्षयतः यशस्वी ज्ञानसम्पन्नः सुशीर्वश्च समाधिमान् प्रजापतिः समश्रीमान् दाता रिपुनिचूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदाङ्गतत्त्वज्ञः धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिर्मान् प्रतिभानवान् पादु सर्वलोकप्रियः साधुः रदिनात्मा विचक्षणः सर्वदा विगतः सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव विष्णुसदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशक्रोधे क्षमया पृथिवी समः धने समत्यागे सत्ये धर्मैवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यौवराज्येन संयुक्तं मैच्छत्प्रीत्या महीपतिः तस्याभिक्षेम सम्भारान् दृष्ट्वा भार्यत कैकयी पूर्वं दत्तवरा देवी परमेन मया च विवासनं च रामस्य भरतस्याभिषेचनम् स सत्यवचनाद् राजा धर्मपाशेन संयुतः विवासयामास सुतं रामं दशरथप्रियं स जगामवनं वीरः प्रतिज्ञामनुपालयन् पितुर्वचनिर्देशात् कैकेयः प्रियकारणा तं व्रजन्तं प्रियो भ्रात्रा लक्ष्मणो जगामः स्नेहद्विनयसम्पन्नः सुमित्रानन्दवर्धनः भ्रातरं दयितो भातृः सौभात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमा वधू सीताप्यनुगता रामं ससिनं रोहिणीयता पौरैनुकतो दूरं पित्रा दशरथेन च शृङ्गवेरपुरे सूदं गङ्गाकूले व्यजत्ययत् कुहामासाद्य धर्मात्मा निशाताधिपतिं प्रियं गुहेन सहितो रामो लक्ष्मणेने च सीतया देवनेने वधं गत्वा नदीस्तीर्वा बहुतकाः
चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसदं कृत्वा रममाना वने त्रयः देवगन्धर्वसङ्गासाः तत्र तेनैव सुखं चित्रकूटं गदे रामे पुत्रशोकात् दुरस्तता राजा दशरथः स्वर्गं जगाम विलपन् सुतं मृते तु तस्मिन् वरदो वसिष्ठप्रमुखैर्विजैः नियुज्यमानो राज्याय नैच्छद्राज्यं महाबलः स जगामवनं वीरो रामपादप्रसादकः गत्वा तु स महात्मानं रामं सत्यपराक्रमम् अयाचत् भ्रातरं रामम् आर्यभावपुरस्कृतः त्वमेव राजा धर्मज्ञ इति रामं वचो ब्रवीत् रामोऽपि परमोदारः सुमुखः सुमहायशाः न चैच्छत्पितुरादेशात् राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः निवर्तयामास ततो भरतं भरताग्रजः स काममनवाप्यैव रामपादावुपस्पृशन् नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया गते तु भरते श्रीमान् सत्यसन्धो जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेघाग्रो दण्डकान् प्रविवेशग प्रविश्यदु महारण्यं रामो राजीवलोचनः विरात्तं राक्षसं हत्वा शरभङ्गं ददर्शः सुदीक्ष्णं चाप्यगस्त्यं च अगस्त्य भ्रातरं तथा अगस्त्यवचनाच्चैव जग्राहैन्द्रियं सरासनम् घट्कं च परमप्रीतग तूणे साक्षय सायघौ वदतस्तस्य रामस्य वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे वदायासुररक्षसां सदेशां प्रीतिशुश्राव राक्षसानां ददावने प्रतिज्ञातश्च रामेण वदः संयति रक्षसां ऋषीणाम् अग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव तदा जनस्थाननिवासिनी विरूता शूर्पणः राक्षसी कामरूपिणी तदशूर्पणखा वाक्या बुद्युग्धान् सर्वराक्षसान् करं त्रिशिरसं चैव दूषणं चैव राक्षसां निजगानरणे राम शेषां चैव पदानुगान् वने दस्मिन्निवसदा जनस्थाननिवासिनां रक्षसां निगदान्यासन् सहस्राणि चतुर्दश ततो ज्ञातिवदं श्रुत्वा रावणं क्रोधमूर्छितः सहायं वरयामास मारीचं नाम राक्षसं सपार्यमाण सुबहोषो मारीचेन स रावण न विरोधो बलवता क्षमो रावणदेन ते अनादृज्यदु तत्त्वाद्यं रावणकालशोदितः जगामसहस्रमारीचः तस्याश्रमपदं तदा देन माया विना दूरम् अभवात् कृपात्मजौ जहार भार्यां रामस्य गृद्धं हत्वा जटायुषं गृद्धं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिलीं राघवः शोकसन्तप्तो विललापकुलेन्द्रियः ततस्तेनैव शोकेन वृद्धं दग्ध्वा जटायुषं मार्गमाणो वने सीतां राक्षसां सन्ददर्शः
कबन्धन्नामरूपेण विकृतं घोरदर्शनं तन्निहत्य महाबाहुः ददाह स्वर्गतश्च सः स चास्य कथायामास शबरीं धर्मचारिणीं श्रवणीं धर्मनिपुणम् अभिगच्छेति राघवम् सोऽभ्यगच्छन्महातेजाः शबरीं सूत्रसूधनः शबर्या पूजितः सम्यग् रामो दशरथात्मजः पम्पातीरे हनुमता सङ्गतो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वं संशद्रामो महाबलः आदितस्तद्य यथावृत्तं सीतायाश्च विशेषतः सुग्रीवाश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः चकार सख्यं रामेण साक्षिकं ततो वानरराजेन वैरानुकथनं प्रति रामाया वेदितं सर्वं प्रणया दुःखितेन च प्रतिज्ञातं च रामेण तदा वालिवधं प्रति वालिनश्च बलं तत्र कथयामास वानरः सुग्रीवः शङ्कितः साक्षीत् नित्यं वीर्येण राघवे राघवप्रत्ययार्थं तु दुन्दुभेः कायमुत्तमं दर्शयामास सुग्रीवो महापर्वतसन्निभम् படிங்க स्मयित्वा महाबाहुः प्रेक्षेत् शास्ति महाबलः पादाङ्गुष्ठेन शिक्षेप सम्पूर्णं दशयोजनं बिभेद च पुनः तालान् सप्तैकेन मकेशुना गिरिं रसातलं चैव जनयन् प्रत्ययं तथा ततः प्रीतमनास्तेन विश्वस्त च महाकपिः किष्किन्धां रामसहितो जगाम च गुहां तदा तदोगच्छ वरीवरः सुग्रीवो हेमपिङ्गळग तेन नादेन महता निर्जगाम हरीश्वरग अनुमान्यं तदा तारां सुग्रीवेन समागतः निजगान च तत्रैनं शरैणैकेन राघवः ततः सुग्रीववचनात् हत्वा वालिनमागवे सुग्रीवमे तत्राज्ये राघवः प्रत्यपादयत् स च सर्वान् समानीय वानरान् वानरर्षभः दिशः प्रसत्थापयामास तितृक्षुर्जनकात्मजां ततो कृत्रस्य वचनात् सम्पादेर्हनुमान् बली सदयोजनविस्तीर्णं पुप्लुवे लवणार्णवम् तत्र लङ्कां समासाद्य पुरीं रावणपालितां तदर्श सीतां ध्यायन्तीम् अशोकवनिकां गतां निवेदयित्वा विज्ञानं प्रवृत्तिं विनिवेद्य च समाश्वास्य च वैदेहीं मर्दयामास दोरणम् पञ्चसेनाग्रहान् गत्वा सप्तमन्त्रिसुधानपि शूरमर्चं च निष्पिष्य गगनं समुपागमते अस्त्रेणोन्मुक्तमात्मानं ज्ञात्वा वैतामगाद्वरात् मर्दयन् राक्षसान् वीरो यन्द्रिनस्तान्यतृच्छया ततो दत्त्वा पुरीं लङ्कां मृते सीतां च मैथिलीं रामाय प्रियमाख्यातुं पुनरायान् महाकपिः सोऽभिगम्य महात्मानं कृत्वा रामं प्रदक्षिणं न्यवेदयद मे आत्मा
दृष्टासीतेति तत्पतः ततः सुग्रीवसहितो गत्वा तीरं महोदधेः समुद्रं चोभयामास शरैरादित्यसन्निभैः दर्शयामास चात्मानं समुद्रसरितां पतिः समुद्रवचनाच्चैव नभं सेतुमकारयत् तेन गत्वा पुरीलङ्कां हत्वा रावणमाघवे रामः सीतामनुप्राप्य पराव्रीडामुभागमत् तामुवाच ततो रामः परुषं जनसंसदि अमृष्यमाणा सा सीता विवेश जलनं सदी तदोक्तिवचनात् सीतां ज्ञात्वा विगतकल्मषां बभौ रामः सम्प्रहृष्ट पूजितः सर्वदैवतैः कर्मणा तेन महता त्रैलोक्यं सचराचरं सदेवर्षगणं तुष्टं राघवस्य महात्मनः अभिशिष्य च लङ्कायां राक्षसेन्द्रौ विभीक्षणं कृतकृत्यस्तदा रामः विज्वर प्रमुमोदः देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो राम पुष्पकेन सुकृत्कृतः भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः प्रतस्यान्तिकं रामो हनुमन्तौ व्यजर्चयत् पुनराख्यायिकां जल्पन् सुग्रीव सहितस्तदा पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा नन्दिग्रामे जटां हित्वा भ्रातृभिः सहितो नगः रामः सीतामनुप्राप्य राज्यं पुनरवाप्तवान् प्रहृष्टमुदितो लोकः तुष्टः पुष्टः सुधार्मिकः निरामयो ह्यरोगश्च दुर्भिक्षपयवर्जितः न पुत्रमरणं केचित् द्रक्ष्यन्ति पुरुषा क्वचित् नार्यश्चाविधवा नित्यं भविष्यन्ति पतिव्रताः न चाग्निजं भयं किञ्चित् नाप्सु मज्जन्ति जन्तवः न वातजं भयं किञ्चित् नापि ज्वरकृतं तथा न चापि क्षुद्भयं तत्र न तस्करभयं तथा नगराणि च राष्ट्राणि धनधान्ययुतानि च नित्यं प्रमुदिता सर्वे यथा कृतयुगे तथा अश्वमेधशतैरिष्ट्वा तथा बहुसुवर्णकैः गवं कोट्ययुतं दत्त्वा ब्रह्मलोकं प्रयास्यति असङ्गेयं धनं दत्त्वा ब्राह्मणोऽप्यो महायशाः राजवंशान् शतगुणान् सदा पयिष्यति राघवः चादुर्वर्ण्यं च लोकेऽस्मिन् स्वे स्वे धर्मे नियोक्ष्यति दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकं गमिष्यति इदं पवित्रं पावनं पुण्यं देवैश्च सम्मितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते एतदाख्यानमायुक्ष्यं ये पठन् रामायणं नरः स पुत्रपौत्रः सहनः प्रत्ये सर्वे स्वर्गे महीयते पठन् विजयोत्वाकृशः पद्ममीयात् स्यात् क्षत्रियो भूमिपतित्वमीयात् वणिज्जनः पुण्यफलत्वमीयात् जनच्छूत्रो विमहत्वमीयात् इति श्री संक्षेप रामायणं समाप्तम् इत्यर्थे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये श्रीमद् बालकाण्डे श्रीरामायण कथा संक्षोभ नाम प्रथम सर्गः समाप्तम्। अथ एकश्लोकी सुन्दरकाण्डं
यस्य श्रीहनुमाननुग्रहफलात् तीर्णां पुतिर्लीलया लङ्कां प्राप्य निशाम्य रामतयितां पङ्क्त्वा वनं राक्षसान् अक्षातीन् विनिहत्य वीक्ष्य दशकं त्यक्त्वा पुरीं तां पुनः तीर्णाब्धिः कपितीर्थो यमनमत्तं रामचन्द्रं भजे इति एकश्लोकी सुन्दरकाण्डं समाप्तम्। हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण हरे मङ्गलं मङ्गलं कोशसे कोशलेन्द्राय महनीय गुणाब्धये चक्रवर्तितनूजाय सार्वभौमाय मङ्गलम् सौमित्रिणा च जानक्या चापपाणासिधारिणे संसेव्यया सदा भक्त्या स्वामिने मम मङ्गलम् दण्डकारण्यवासाय खण्डितामरशत्रवे कृत्रराजाय भक्ताय मुत्थितायस्तु मङ्गलम् आसाद्य नगरीं दिव्याम् अपि शिक्त्या सीतया राजाधिराजराजाय रामभद्राय मङ्गलम् मङ्गलाशासनपरैः आचार्य पुरोगमैः सर्वैश्च पूर्वराचार्यैः सत्कृतायास्तु मङ्गलम् कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीनारायणायेति समर्पयामि। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ ॐ श्रीगुरुभ्यो नमः हरिः ॐ।